महाकाली ध्यानम्। ओम खड्ग चक्र गदेषु चाप परिधान शूलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां यां हन्तुं मधुकैटभौ जलजभूस्तुष्टावसुप्ते हरौ नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां। ब्रह्मकृता देवी स्तुतिः। त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मयि महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रि त्वं श्रेस्त्वमीश्वरे त्वं ह्रे त्वं बुद्धिर्बोधलक्षणा लज्जापुष्टेस्तथा तुष्टे त्वं शान्ति क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुसण्डी परिधायुधा सौम्या सौमतराशेष सौम्येभ्यस्त्वतिसुन्दरी परापरानां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद् वस्तु सदसद्वाखिलात्मिके तस्य सर्वसया शक्तिः सा त्वं किं स्तूयसे तदा
यया त्वया जगत्स्रष्टा जगत्पादात्ति यो जगत् सोऽपि निद्रावशन्नीत कस्त्वां स्तोतुमिहेश्वर विष्णुशरीरग्रहणम् अहमीशान एव च कारितास्ते यदोदस्त्वां कस्तोतुं शक्तिमान् भवेत् सात्वमित्थं प्रभावैस्वै उदारैर्देवि संस्तुता मोहयैतौ दुराधर्षौ असुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च प्रियतामस्य हन्तुमेतौ महासुरौ बोधश्च प्रियतामस्य हन्तुमेतौ महासुरौ।